नमस्सर्वेभ्यः। अद्य परमलघुमञ्जूषायाः अष्टमः पाठः, मार्च् मासस्य 20 दिनाङ्कः। अद्य वयं लक्षणनिरूपणं पठामः। आदौ मङ्गलम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शिवन्नत्वा हि नागेशे नानिन्द्या परमालघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। परमलघुमञ्जूषायां शक्तिप्रकरणम् अधीतम्। तस्य मुख्यांशानां पुनरावर्तनमपि गतपर्याये कृतम्। तत्र कश्चन अभ्यासः आसीत्। आदौ तत् किञ्चित् दृष्ट्वा अग्रे गच्छामः। सुलभः अभ्यासः इत्येव मम मतम्. So if you tried it out, you can raise your hands and let us quickly go through these questions and the answers and then go on to Lakshana. Okay. So anybody who wants to try, we can take maybe 2 questions each in the first set. Yes, Ron. नमस्ते। Namaste. स्फोटो नामकः अर्थवाचकः शब्दः। अर्थवाचकः शब्दः स्फोटः. Okay. So dhvanihi na. So what we hear externally, the external dhvani is not considered as spota. So that which conveys meaning, the shabda which conveys meaning is called spota. Spotaha nama arthavachaka shabdaha iti sadhu. स्फोटः कतिविधः इत्युक्ते अष्टविधः। स्फोटः अष्टविधः जानीमः। पदवाक्य वर्णपदवाक्य इत्यत्र भेदद्वयं जातिव्यक्तिभेदेन अखण्डपदस्फोटः अखण्डवाक्यस्फोटः इति अष्टविधस्फोटः। धन्यवादाः। नेक्स्ट, एनिबडी एल्स? Quickly please. So even if you have not tried at home, you could just do it here. These are quite easy ones. Sharada, I think you have to unmute yourself. You have mute. श्रूयते वा? श्रूयते, वदतु। कः मुख्यः? अखण्डवाक्यस्फोटः। अखण्डवाक्यस्फोटः एव मुख्यः, स एव वस्तुतः स्फोटः इति सिद्धान्तः। नेक्स्ट वन। वर्णस्फोटे वर्णशब्दस्य कः अर्थः? अकारादि। अकारादि इति वा? ईश्वर न, तत्र प्रकृतिप्रत्ययाः इत्यर्थः वस्तुतः। यतोहि प्रत्येकं वर्णस्य अर्थवत्वं न भवति. So the individual letters do not convey any meaning. It is the prakriti and pratyaya. अतएव वस्तुतः वर्णशब्दस्य एते त्रयः अपि अर्थाः सन्ति. It means letters, it also means colors. Asmin, it's only in this context that it is used to mean the prakriti pratyaya and not individual letters, because individual letters do not carry meaning. It is the prakriti and pratyaya which carries meaning. Okay. Next. Shivaram Kulkarni. नमो श्रूयते वा? श्रूयते। प्रश्नः? लोके अर्थबोधकत्वं कस्य? वाक्यस्य। वाक्यस्य। लोके वाक्यस्यैव इति। शाब्दबोधे किं किम् अपेक्षितं? What are the necessary factors for शाब्दबोध?
वृत्तिविषयक उद्भूतसंस्कारः। तावदेव. I told in the beginning there can be multiple answers for a question. So वृत्तिग्रहः अपि अस्ति। वृत्तिग्रहः आवश्यकः। आदौ वृत्तिग्रहः, ततः तद्विषयकः वृत्तिविषयक उद्भूतसंस्कारः। अलम् एनिथिङ्ग् एल्स्? पदस्य ज्ञानम् अपि अपेक्षितं। स्वाश्रय पदज्ञानमपि अपेक्षितं। व्याकरणज्ञानं न अपेक्षितं। पदनिष्पत्तिः अपेक्षितं वा? प्रकृतिप्रत्ययज्ञानं? प्रकृतिप्रत्ययज्ञानं न अपेक्षितं। पदनिष्पत्तिशब्देन तदेव अपेक्षते। का प्रकृतिः प्रत्ययः अतः वृत्तिग्रहः, वृत्तिविषयकः उद्बुद्धसंस्कारः, पदस्य ज्ञानम् इत्येतत् त्रयमपि शाब्दबोधे अपेक्षितम्। धन्यवादः। मृदुला, you should unmute yourself. You have a microphone icon. You should click on it to unmute yourself. मृदुला, न श्रूयते। इदानीं श्रूयते वा? वदतु। कश्चित् बालकः गौः इति शब्दम् उच्चारयति, तस्य शाब्दबोधे कस्य कस्य भानं? जस्ट् बै द शब्द किं किं ज्ञानम् उत्पद्यते? वदतु। तस्य शाब्दबोधे गोत्वस्य आकारस्य आकाश इत्यस्ति। आकारः न, आकाशः। शब्दाश्रयः आकाशः। नैव, गोत्वस्य प्राणित्वस्य च भानं। प्राणित्वस्य गो व्यक्तेः भानं तु न भवति खलु? कुतो न भवति? कः अर्थः? गौः इत्यस्य गोत्वविशिष्टा गौः इत्यर्थः। जातिः व्यक्तिं विना न तिष्ठति। सो जाति कैनॉट एक्सिस्ट विथआउट द व्यक्ति। अतः जातिव्यक्त्योः उभयोः भानं भवति। प्राणित्वस्य भानं भवति वा गौः इत्यस्य उच्चारणेन? गौः इत्यस्य उच्चारणेन तस्य 4 पादाः सन्ति, अतः गोत्वं यदस्ति तद्वति। तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्तिग्रहः। अत एव गुडः इत्युक्ते मधुरत्वस्य भानं न भवति इति प्रतिपादितं। यः धर्मः अवच्छेदकत्वेन अस्ति तस्यैव शाब्दबोधः। गौः प्राणी इति ज्ञानं तु जायते, किन्तु शब्देन न ज्ञायते, तत्तु अन्यप्रमाणेन ज्ञायते। यथा गुडः इत्युक्ते माधुर्यस्य भानं भवति, किन्तु शब्दतः न। शब्दशः गोत्वविशिष्टा गौः इति गोत्वस्य गोव्यक्तेरेव भानम् इति सिद्धान्तः। अस्तु, तार्किकमतानुगुणं शक्तिः। मृदुला, भवत्याः एव द्वितीयः प्रश्नः। तार्किकमतानुगुणं शक्तिः ईश्वरेच्छा। तावदेव? तावदेव। Other answers, are they or not? ईश्वरेच्छा शक्तिः सैव संकेतः। सो ईश्वरेच्छा एव संकेतः, संकेतः एव शक्तिः इत्यपि तेषां मतं। ततः परपदार्थयोः सम्बन्धः, सैव शक्तिः सम्बन्धः। अतः तार्किकमते
अस्मात् पदात् अयमर्थो बोद्धव्यः इति ईश्वरेच्छा शक्तिः सैव संकेतः सम्बन्धः शक्तिरेव संकेतः स एव सम्बन्धः इति तार्किकानां मतं भेदः न प्रतिपाद्यते तैः अत एव किल इच्छा नाम सम्बन्धः न भवितुमर्हति इति नागेशेन तत् निराक्रियते त्रयमपि युक्तं त्रयमपि समानम् इति तेषां सिद्धान्तः अस्तु धन्यवादाः नेक्स्ट् अन्ये ऋतंभर श्रूयते वा वैयाकरणमतानुगुणं शक्तिः पदपदार्थयोः सम्बन्धः वाच्यवाचकभावः वाच्यवाचकभावः परपर्याय अन्यत् इतरेतराध्यासः is that shakti नास्ति खलु न शक्तिः न भवतु विश्वासः शक्तिः न इतरेतराध्यासः शक्तिग्राहकः न तु स्वयं शक्तिः तादात्म्यम् अपि सम्बन्धः न तु शक्तिः सामर्थ्यं न शक्तिः सो अग्रिमम् परपदार्थयोः मध्ये कीदृशः सम्बन्धः नास्ति संयोगसम्बन्धः नास्ति वाच्यवाचकभावः सैव शक्तिः तादात्म्यं शक्तिः त्रयमपि वाच्यवाचकभावः शक्तिः इत्येतत् पर्यायौ तादात्म्यसम्बन्धः अपि अस्ति संयोगसम्बन्धः नास्ति अस्तु धन्यवादाः so the in understanding Vyakarana you should know both what is yes and what is no उभयस्यापि ज्ञानम् अपेक्षितं तदर्थमेव एतादृशाः प्रश्नाः दत्ताः सामान्यतः अस्तु एकम् उत्तरं चिनुमः अन्यत् युक्तं वा न वा इति वक्तुं सम्यक् ज्ञानम् अपेक्षितं यदा सम्यक् अध्ययनं क्रियते तदा ज्ञायते दिस् इस् करेक्ट् एंड दिस् इस् नाट् करेक्ट् उभयस्यापि ज्ञानं शास्त्रे अपेक्षितं नेक्स्ट क्वेश्चन anybody else wants to try Bhanu Prakash good morning ma'am can you hear me ha shruyate vadat for the 11th question eteshu kim yuktam shaktam padam shakyah arthah shaktih sambandhah correct so shaktam padam shakyah arthah shaktih sambandhah 12th question Vyakarana siddhante आदातु सम्बन्धः तयोः I am guessing this बौद्ध पदार्थस्य स्फोटस्य च बौद्ध पदार्थस्य स्फोटस्य च सम्बन्धः समीचीनं because बाह्य पदार्थस्य न श्रुतस्य शब्दस्य अपि न so बौद्ध पदार्थस्य स्फोटस्य इव तादात्म्यम् अङ्गीक्रियते thank you next विजयलक्ष्मी श्रूयते वा श्रूयते वदतु तार्किकसिद्धान्ते अपभ्रंशैः शाब्दबोधः कथं भवति साधुशब्दस्मरणद्वारा अपभ्रंशशब्दः किम् इति ज्ञानं भवति only one anything else शक्तिभ्रमेण सत्यं ये व्युत्पन्नाः अर्थात ये साधुशब्दं जानन्ति तेषां साधुशब्दस्मरणद्वारा शाब्दबोधः ये तु न जानन्ति असाधुं शब्दमेव जानन्ति तेषां तु शक्तिभ्रमेण शाब्दबोधः इति तार्किकसिद्धान्तः वैयाकरणसिद्धान्ते तु साधुशब्दस्मरण न जानाति तत्समये अपभ्रंशशब्दः अस्ति वैयाकरणसिद्धान्ते अपभ्रंशैः शाब्दबोधः कथं भवति शाब्दबोधः न भवति वा
Will you not understand? शाब्दबोधं ज्ञानं न अस्ति, सम्यक् शाब्दबोधं ज्ञानं न अस्ति। न इदानीम् एकः शब्दः अस्ति, साधुशब्दः नाम गौः, असाधुशब्दः गावी। गावी इत्युक्ते अर्थस्य बोधः भवति वा न वा? अर्थस्य बोधः भवति। तदेव भवति चेत् कथं भवति? शाब्दबोधो भवति इत्यस्य अर्थः, अर्थस्य अवगमनं भवति वा इत्यर्थः। अर्थः बुध्यते चेत् कथं बुध्यते? शक्तिभ्रमेण। तत्तु तार्किकसिद्धान्तः। तार्किकानां मते शक्तिभ्रमः। सो तार्किकस्य वस्तुतः शक्तिः नास्ति असाधुशब्देषु, भ्रमः भ्रमज्ञानम् इति तार्किकानां मतम्, अथवा साधुशब्दस्मरणद्वारा भवति इति तार्किकानां सिद्धान्तः। वैयाकरणसिद्धान्ते कथम्? I am not able to. No problem. शक्तिः अस्ति according to Vaiyakaranas, यथा असाधुशब्दान् यथा साधुशब्दानां तथा अपभ्रंशानाम् अपि शक्तिः अस्ति. So even अपभ्रंशास् have the capacity to convey meaning. अतः शक्तिः अस्त्येव इति वैयाकरणसिद्धान्तः. Whether it is a correct word or wrong word, it still has the shakti to convey the meaning. अतः शक्त्या प्रतिपदे शक्तिः अस्ति इति सिद्धान्तः। आमां, साधुशब्देषु यथा अस्ति तथा असाधुशब्देषु अपि अस्ति। तर्हि कः विशेषः असाधुशब्दानां साधुशब्दानाम् इति चेत् साधुशब्दप्रयोगेण धर्मः अथवा अभ्युदयः असाधुशब्दप्रयोगेण न भवति इत्येव। समानायाम् अर्थावगतौ शब्दैश्च अपशब्दैश्च. So अर्थावगति or शाब्दबोध is the same whether it is a correct word or the wrong word. शास्त्रेण धर्मनियमः धर्मः धर्मप्रयोजकाः साधुशब्दाः इति सिद्धान्तः. Next, anybody else? Sheila? Are you speaking? हाँ. पदानां साधुत्वं नाम किम्? श्रूयते वा? श्रूयते, वदतु। आम्, पदानां साधुत्वं नाम व्याकरणान् अनुवाक्यत्वं। तावदेव? पुण्यजनकावच्छेदकत्वं वा? सत्यं, पुण्यजनकतावच्छेदकत्वम् उभयमपि अस्ति। साधुत्वं नाम व्याकरण अन्वाख्यत्वं, पुण्यजनकतावच्छेदकत्वं वा इति नागेशः परमलघुमञ्जूषायां वदति. So being conforming to the rules of Vyakarana and generating punya, having the capacity to generate punya. Vastutah tadeva sadhutvam ityapि vadanti, yatohi केचन आर्षप्रयोगाः व्याकरण अनन्वाख्यया अपि पुण्यं जनयन्ति इत्यतः तेषां साधुत्वम् उच्यते. पंकज पदे कीदृशी शक्तिः? योगरूढिः. योगरूढिः, सम्यक्. Anybody else who has not tried? Would you like to try? There are 4 more questions in this. Sadagopan Mahoday, you have to unmute yourself. एतेषु कः शब्दः यौगिकः न? पिता. पिता इति यौगिकः इत्युक्ते अवयव अर्थानुगुणं यस्य अर्थः न भवति. श्रोता, श्रु इति धातुः कर्ता, श्रवणकर्ता, he who hears इत्यर्थः यौगिकः. शङ्करः, शं नाम मङ्गलं करोति इति शङ्करः, सोऽपि यौगिकः. कृतिः, कृ इति धातुः तस्य भावार्थे नाम क्रिया इत्यर्थे प्रत्ययः. अतः सर्वत्र प्रकृतिप्रत्ययविभागः अस्ति, पिता इत्यत्र नास्ति. सः
रूढः शब्दः। मण्डपः इति पदं कीदृशं यौगिकरूढं? यौगिकरूढं योगेन अन्यः अर्थः नाम मण्डं पिबति इति मण्डपः इत्यर्थः। रूढ्या तु गृहविशेषः इति भिन्नः अर्थः प्रतीयते योगेन रूढ्या च, अतः यौगिकरूढं मण्डपपदम्। धन्यवादाः। So the last two questions. Anybody? Padmavati, mommy, you have to unmute yourself. भीमार्जुनौ इत्यत्र अर्जुनशब्दस्य शक्तिनियमेन किं सहायकं? साहचर्यं। साहचर्यं, सत्यं. So because of sadrishya of being Kunti putras, they are taken together. Remember, this is not the same as Ramarjunau. Ramarjunau ityatra tu virodhah pratiyate, atra tu sahacharyena shaktihi jnayate. Next. मित्राय रवये नमः इत्यत्र मित्रशब्दस्य शक्तिनियमनं किं सहायकम्? व्यक्तिः नाम जेंडर। मित्राय रवये नमः, तत्र पुस्तके दत्तम् उदाहरणं मित्रं भाति मित्रः भाति, तत्र लिङ्गव्यत्ययः ज्ञायते, किन्तु मित्राय इत्यत्र पुल्लिङ्गे वा नपुंसके वा समानं रूपं किल, कथं ज्ञायते? How do you understand here? कथं ज्ञायते? मित्राय मित्रशब्दस्य कः अर्थः अत्र? अत्र सूर्यः। सूर्यः इत्यर्थः। कथं ज्ञायते? रवि शब्दात्। रवि शब्दात् अन्यस्य शब्दस्य सन्निधिः, because of the similar समानाधिकरण्य शब्द we have. अत्र तु लिङ्गं, लिङ्गं नाम जेंडर, पुंलिङ्गं स्त्रीलिङ्गम् इति स्वीकृत्य अत्र न शक्यते। सामान्यतः मित्रः मित्रम् इति यदि प्रथमा विभक्तौ प्रयोगः तदा ज्ञायते, अत्र तु अन्यस्य शब्दस्य सन्निधिः रवि शब्दस्य सान्निध्यात् ज्ञायते। Any doubts about any of the answers? Anything to be debated or any questions? So we'll go to the next one. To divide the words into Rudha, Yogika, Yoga Rudha and Yogika Rudha. So, who wants to try this? We can do maybe 5 and 5. So, yes, Bhanu Prakash. Good morning. Kumbhakarah Yogikam. Yogikam. Kumbham karoti iti kumbhakarah. Ataha yogikam. Nadi. Nadi is rudham. Rudham. Nadi. So tatra prakriti pratyaya dwara arthaha na jnayate. Gatavan is yogika. Yogikam. So gam dhatuhu tasya kartarthe bhutakale kartarthe pratyayah. Mala is rudham. Rudham. Parthaha yoga rudham. Yoga rudham. Yes, mostly because even though prithayaha apatyam athva prithayaha ayam parthaha ityuchyate, but it is most commonly used to refer to Arjuna and not to the others. So ataha yogaha rudhihi yatha pankajam pankejatam anyesham न भवति प्रायेण कमलस्य, तथा पार्थशब्दः प्रायेण योगरूढः। कदाचित् तु अन्येषां युधिष्ठिर भीमयोरपि प्रतीतिः भवति, but most commonly it is used in the sense of Arjuna.
and hence in the sense of Arjuna it is yoga rudha. Okay, dhanyavada. Anybody else? The next 5. अन्ये केऽपि वक्तुम् इच्छन्ति? Why is this difficult? तत्र अहं चिन्तयामि गौः इति रूढं भवति. गौः रूढं. Yes. मनसीजः योगरूढम् इति चिन्तयामि. कः अर्थः? कामदेवः इति सत्यं. कामदेवः, कामः इत्यर्थः. मनसि जायते. So there are many things which are born in the mind, all the bhavas. किन्तु तत्र मन्मथस्यैव मनसिज इति व्यवहारः. अतः यौगिकं योगः रूढं रूढिः इति उभयोः मेलनेन योगरूढः शब्दः. महारजतम्. तत्र निश्चयेन वक्तुं न शक्नोमि. तत्र यौगिकम् इति मन्ये. वस्तुतः यौगिकरूढं. महत् रजतम् इत्यर्थे यौगिकं, where it means a silver which is good, but वस्तुतः महारजत शब्दस्य सुवर्णम् इत्यर्थः. It means gold. Okay, so रूढ्या सुवर्णं बोधयति, योगेन तु महत् रजतं बोधयति. So two different meanings through yoga and rudi. Atah yogika rudhaha shabdaha. Raghavah. Yoga rudham bhavet. Yoga rudham va yogikam va. It is a. Do we always understand Rama by Raghava, or all of the dynasty of Raghava? So I don't know actually. I just gave it, so I'm also not sure. So it's debatable. I mean, you could, I think, substantiate either, because Raghava shabdasya vyavaharaha sarveshamapi bhavati iti chet yogikam, prayena ramasyaiva bhavati iti chet yogarudham. So I would say I don't know for sure. रावणारि तु योगरूढं भवेत्. रावणारिः इति तु योगरूढमेव, यतोहि रामाद् अन्येषां रावणारिः पदेन व्यवहारः न भवति. Even though Ravana had many enemies, रावणारिः इति पदेन तु रामस्यैव भानं भवति. अतः रावणारिः इति योगरूढं. So राघवपदस्य, well, we have to think. भवतु. धन्यवादाः. Okay, so the last one. Hari shabdasya asmin vakye kutra shaktihi kim niyamakam. Okay, what is the meaning and how do we decide that? Who wants to take this? Yes, Mridula, you have to unmute yourself. सशंखचक्रः हरिः विष्णुः. विष्णुः. कथं किं नियामकम्? शंखचक्र नियामकः. किं शंखचक्रौ अत एव ज्ञायते तत् किं. we saw that shloka संयोगो विप्रयोगश्च साहचर्यं विरोधिता इत्यादि. तेषु कः? शंखचक्रयोः हरेः कः सम्बन्धः? संयोगः. संयोगः. तेषां संयोगेन सः हरिः. यथा सवत्सा धेनुः इत्यत्र धेनुशब्दात् गौः ज्ञायते, एवं सशंखचक्रो हरिः इत्यत्र संयोगेन हरिशब्दस्य विष्णौ शक्तिः इति नियम्यते. अग्रिमम्. अवज्रः हरिरागतः. इन्द्रः.
इन्द्रः अत्र हरिशब्दस्य इन्द्रः इत्यर्थः कथम् अवज्जः विरोधिता विप्रयोगः विरोधिता इति द्वयोः परस्परं विरोधः अथवा सादृश्याभावः इति स्वीक्रियते विप्रयोगः रामार्जुनौ इत्यत्र विरोधः अत्र तु विप्रयोगः वस्तुतः इन्द्रस्य वज्रेण संयोगः सामान्यतः ज्ञातः प्राप्तिपूर्वकः निषेधः इत्यनेन अत्र विप्रयोगेन इन्द्रः इत्यर्थः धन्यवादाः एनिबडी एल्स् सो सशङ्खचक्रो हरिः इत्यत्र संयोगेन विष्णुः इत्यर्थः अवज्रो हरिरागतः इत्यत्र विप्रयोगेन इन्द्रः इत्यर्थः हरीश्वरः सुग्रीवः एनिबडी एल्स् क्विकली लेट्स गो ऑन टू लक्षणा शीला हरीश्वरः सुग्रीवः रामः वा न न न कः सुग्रीवः एव हरीश्वरः सुग्रीवः हरीश्वरः हरीणाम् ईश्वरः नाम राजा तर्हि हरिशब्दस्य कः अर्थः वानरः इत्यर्थः वानरराजः सुग्रीवः इत्यर्थः कथं ज्ञायते अत्र वानरः संयोगेन कस्य संयोगः संयोगः साहचर्ये व्यक्तिद्वयम् अपेक्षितम् if there are two different persons being together we say sahacharya here it is only one ramo jamadagnyah so shabdasya anyasya sannidhihi we know harishwara because the word sugriva is there we know who is sugriva सुग्रीवः हरीश्वरः इति उक्तत्वात् तत्र वानरः इत्यर्थः प्रतीयते अतः शब्दस्य अन्यस्य सन्निधिः because of the presence of the word sugriva we know that hari is vanara आमाम् क्षम्यताम् no चिन्ता नास्ति I mean that is the purpose of this we have to think and decide that's all उत्कृष्टाः हरयः वायुवेगेन धावन्ति I thought this was a deer. No, a horse. Harishabd. Horse. Yeah. They dhavanti arthana samarthyam, correct. So because of the samarthya, the dhavana samarthya of being associated with that. So samarthyena ashvaha ityarthaha pratiyate. Samyak. Dhanyavada. Ritambhara, the last two. Ekadaka. हरिहरौ नमस्कार्यौ அதுல வந்து சிவா விஷ்ணு संयोगेनवा साहचर्येण see sahacharya is being two people व्यक्त्योः परस्परं किं सादृश्यम् इत्यर्थः साहचर्यम् इति संयोग is like shankha chakra being associated with hari भेदः अस्ति so there is a slight difference so sahacharyena hari shabdasya vishnuh ityarthah next स्वगुहायां हरिष्यते इति सिंहः वा सिंहः इत्यर्थः कथं ज्ञायते देशः so the place because of the mention of that particular place गुहायां or vane or something so atah shakti niyamakam evam okay so thank you so anena shakti nirupanam I hope you all understood what is shakti so agrimam lakshana dvitiya vrittihi lakshana ityuchyate lakshanayaam kinchid adhitam punah nanu lakshana kah padartha iti chet atra tarkikaah स्वशक्य संबंधः लक्षणा यः स्वस्य पदस्य शक्यार्थः यः तेन संबंधः लक्षणा इति वदन्ति सा च द्विधा गौणी शुद्धा च गौणी लक्षणा शुद्धा लक्षणा इति लक्षणायाः द्वैविध्यम् स्वनिरूपित
सादृश्य अधिकरणत्व संबंधेन शक्य संबंध्यर्थ प्रतिपादिका गौणी यत्र शक्यार्थेन सह सादृश्य संबंधः भवति सा गौणी गुणाद् आगता गौणी अतः गौणी लक्षणा इत्युच्यते। यथा अग्निर्माणवकः तत्र अग्निसदृशः इत्यर्थः प्रतीयते अतः सादृश्य सा गौणी लक्षणा। तदतिरिक्त संबंधेन शक्य संबंध्यर्थ प्रतिपादिका शुद्धा यत्र अन्यः कश्चित् संबंधः यथा गंगायां घोषः इत्यत्र गंगापदस्य तीरे लक्षणा तत्र गंगा प्रवाहस्य शक्यार्थः प्रवाहः तस्य तीरेण सह संयोगसंबन्धः भवति। सो एतावदधीतम्। अग्रे प्रकारान्तरेणापि सा द्विविधा। सो अन्यः अपि विभागः दृश्यते। एकः शुद्धा लक्षणा गौणी लक्षणा इति अन्यप्रकारेणापि विभागः कर्तुं शक्यः। अजहत्स्वार्था जहत्स्वार्था च। सो जहल्लक्षणा अजहल्लक्षणा इत्युच्यते अतः जहत्स्वार्था लक्षणा अजहत्स्वार्था लक्षणा। जहत् स्वार्थ स्वस्य अर्थः स्वार्थः स्वार्थं जहाति जहाति नाम त्यजति इत्यर्थः सा जहत् स्वार्था। अजहत् स्वार्था स्वार्थं न जहाति न त्यजति इत्यर्थे अजहत् स्वार्था इति लक्षणायाः द्वैविध्यम्। स्वार्थ संवलित परार्थाभिधायिका अजहत् स्वार्था। स्वार्थ संवलित परार्थ सर्वत्र लक्षणायां परार्थाभिधानं भवति। शक्यः यः अर्थः तदतिरिक्तः अन्यः कश्चित् अर्थः प्रतीयत एव सर्वत्र लक्षणायां। तत्र यदि स्वार्थं त्यक्त्वा अन्यमर्थं बोधयति तर्हि जहत्स्वार्था लक्षणा। यदि स्वार्थेन सह अन्यः अपि अर्थः प्रतीयते तर्हि अजहत्स्वार्था इति व्यवहारः। स्वार्थ संवलित नाम सहकृत स्वार्थेन सह परार्थाभिधायिका अजहत् स्वार्था। तेन छत्रिणो यान्ति कुन्तान् प्रवेशय यष्टीः प्रवेशय काकेभ्यो दधिरक्ष्यताम् इत्यादौ। सो एते सर्वे अजहत् स्वार्था इत्यस्य उदाहरणरूपाः। सो ऑल दीस् प्रयोगास् आर एक्साम्पल्स् ऑफ अजहत् स्वार्था लक्षणा। छत्रिणो यान्ति कः अर्थः? छत्री सहित सेना। छत्रिणः छत्रम् अस्य अस्ति इति छत्री। सो दोस् हु आर् कैरिंग अम्ब्रेलास् इति अर्थः छत्रिणः। किन्तु छत्रिणो यान्ति इत्यत्र केवलं छत्रग्राहिणः गच्छन्ति इत्यर्थः न। सो छत्रग्राहिणः यत्र सन्ति तादृशी सेना गच्छति। सो सेना इस् देर्। So in that a part is those who are bearing the umbrella. Okay, so those umbrellas are indicative of the army, the royal army. अतः छत्री सहित सेना इत्यर्थः अजहत् स्वार्थ। तत्र छत्रिणः अपि गच्छन्ति, छत्रिभिन्नाः अन्ये छत्ररहिताः अपि गच्छन्ति. So here it is a lakshana for chatris along with the sena which they go with. So छत्रिणः सेनया सह एव गच्छन्ति इत्यतः सेनायाः अपि लक्ष्यार्थत्वम् अस्ति, किन्तु अजहत् स्वार्थ. It does not leave the chatris. So the chatris, the umbrella bearers, along with the others of the army, they go. एवं कुन्तान् प्रवेशय इत्यस्ति. कुन्तः आयुध विशेषः. So it is a kind of a lance or a spear is called kunta. Kuntan praveshaya. So send in the spears ityukte kuntastra sahita purushan praveshaya ityartha. Ye purushaha kuntastra sahitaha tan praveshaya ityartha iti lakshyartha. So here by the word kunta we mean men who are holding the kunta. Kuntaha nama astram, astra visheshaha. Tat sahite purushe lakshana. Tatra kuntasyapi grahanam asti. So the kunta is included in the lakshyartha. Kuntastra sahita purushan praveshaya ityartha. Samanah prayogaha yashtihi praveshaya. Yashti means a stick. So send in the sticks. इत्युक्ते यष्टि सहित पुरुषाः इत्यर्थः. एवं काकेभ्यो दधिरक्ष्यताम्.
So this is one of the most famous examples for ajahat swartha. So you are told kakebhyaha dadhi rakshyatam. So a mother tells the boy, dadhi, so curd, it is kept here, kakebhyaha rakshyatam, protect it from the crows. Okay, so does it mean if somebody else, say a dog comes and tries to, or a cat comes and tries to drink the curd, what is the boy supposed to do? Is he supposed to ward it away or not? So अतः केवलं काकेभ्यः इति उपलक्षणम् इत्युच्यते. काकसहित सर्व दध्युपघातकबोधः. So it does not mean protect it from the crows and allow others to spoil it. So protect it from anything. दधिरक्ष्यताम् इत्यत्रैव तात्पर्यम्. सर्वदध्युपघातक. So including the crows, all other animals which try to destroy that dadhi have to be warded off. अतः अत्र सर्वत्र अजहत् स्वार्थः. पदस्य यः शक्यार्थः यथा छत्री, कुन्तः, यष्टिः, काकः इत्यादि पदः यः स्वार्थः तेन संवलितस्य परार्थस्य अभिधानं भवति अजहत् स्वार्थायां लक्षणायां. So what is the example for the jahat swartha? Swartha parityagena itararthabhidayika jahat swartha. Swartha parityagena इतरार्थाभिधायिका अन्त्या. अन्त्या नाम जहत् स्वार्थ. So yatra swarthasya parityagah bhavati. So the swartha is completely left out and only the aparartha is taken. Yatha gangayam ghoshah. Tatra ganga shabdasya pravahah ityarthah sarvatha tyajyate. Tiram iti anyaha arthah eva svikriyate. So tatra jahat swartha lakshana. तत् परित्यागश्च शक्यार्थस्य लक्ष्यार्थ अन्वयिना अनन्वयित्वम्. So what do we mean by परित्याग? यः शक्यार्थः तस्य लक्ष्यार्थ अन्वयिना. यथा गंगायां घोषः इत्युक्ते लक्ष्यार्थः तीरं, शक्यार्थः प्रवेशः. लक्ष्यार्थान्वयी नाम घोषः. लक्ष्यार्थेन तीरेण सह अन्वयः कस्य अस्ति? घोषस्य अस्ति. तस्य घोषस्य प्रवाहे अनन्वयित्वं. वस्तुतः घोषः प्रवाहे नास्ति, तीरे एव अस्ति. अतः तत्र स्वार्थः शक्यार्थः परित्यक्तः, लक्ष्यार्थः तीरमात्रं गृहीतम्. अतः इयं जहत् स्वार्था लक्षणा इत्युच्यते. अतः स्वार्थ परित्यागेन इतरार्थाभिधायिका अन्त्या. अन्त्या नाम जहत् स्वार्था लक्षणा. तत्परित्यागश्च शक्यार्थस्य लक्ष्यार्थ अन्वयिना अनन्वयित्वम्. तेन गां वाहीकं पाठय इत्यादौ. सो अन्यः प्रयोगः अस्ति गां पाठय. वस्तुतः वाहीकम् इति नास्ति, गां पाठय इत्येव. तत्र गोशब्दस्य वाहीकः अत्यन्तं मन्दः इत्यर्थः. सो वस्तुतः गोशब्दस्य धेनुः इत्यर्थः, किन्तु अत्र गां पाठय, धेनोः पाठनं तु न सम्भवति. अतः गां पाठय इत्यत्र गोसदृशः नाम अत्यन्तं मन्दः, साधुः, इस् वेरी स्लो एंड स्लो इन अपटेक इत्यर्थे वाहीकः. वाहीकं पाठय इति वाहीकः लक्ष्यार्थः. तत्र लक्षण गोशब्दस्य. गां वाहीकं पाठय इत्यादौ गोसदृश लक्षणायामपि न गोः तदन्वयी पाठनक्रियान्वयित्वम्. सो अत्र जहत् स्वार्था लक्षणा. गोशब्दस्य यः स्वार्थः नाम पशुः, सः पशुविशेषः, तस्य पाठनक्रियायाम् अन्वयः न भवति. अतः अत्र जहत् स्वार्था लक्षणा. सो गां पाठय, गंगायां घोषः इत्यादिषु जहत् स्वार्था लक्षण. तत्र काकेभ्यो दधिरक्ष्यताम् इत्यादिषु तु अजहत् स्वार्थ. काकादपि रक्षणं करणीयम्, अन्येभ्योऽपि करणीयम्. अत्र तु तथा न. गौः अपि पाठनीया, वाहीकः अपि इत्यर्थः न. गोसदृशः अन्यः कश्चित्, गोः यः शक्यार्थः सः त्यज्यते, अन्यस्यैव ग्रहणं भवति. ओके, तत्र गां पाठय. सो इस् अ क्वेश्चन, कैन यू एक्सप्लेन इट अगेन? यस, गां पाठय इति प्रयोगः. सो टीच दिस कौ इत्यर्थः वस्तुतः प्रतीयते.
ओके तत्र गोः पाठनक्रियायां संभवः नास्ति अत एव लक्षणा स्वीक्रियते राइट सो लक्षणा इज व्हेन द शक्यार्थ डज नॉट फिट अत एव लक्षणां प्रति गच्छामः कथं गोः पाठनं कथं सो हाउ डू यू टीच इज आल्सो नॉट ही सेज पाठय मीन्स टू पठ व्यक्तायां वाचि so patha dhatu is actually meaning to read something okay not just teaching I mean maybe you could teach a cow to sit or to stand so that is not intended here so actually making him learn some to read or write that is what is intended so since the cow cannot be associated with pathaya we go for the lakshyartha and what is the lakshyartha here go sadrishaha so similar to a cow who is very slow moving and not quick in uptake ityarthe ayam prayogah kriyate वाहीकः नाम मंदबुद्धिः इत्यर्थः मूर्खः इत्यर्थः so the meaning of वाहीका is that so वाहीके लक्षणा गोपदार्थस्य यथा गंगायां घोषः इत्यत्र गंगापदस्य तीरे लक्षणा इत्युच्यते एवं अत्र गोशब्दस्य वाहीकः इत्यर्थे लक्षणा स्वीक्रियते तत्र जहत्स्वार्था लक्षणा गोशब्दस्य यः शक्यार्थः सः त्यज्यते केवलं लक्ष्यार्थः एव स्वीक्रियते किमर्थं शक्यार्थस्य गोः लक्ष्यार्थ अन्वयिना लक्ष्यार्थः वाहीकः तदन्वयी पाठनक्रिया अनन्वयित्वम् अस्ति गोः so the go it does not figure in the lakshyartha at all where the shakyartha is also a part of lakshyartha that is the lakshyartha is an expansion of the shakyartha so along with the shakyartha we take something in addition so that then we call it as the ajahatsvartha vritti okay whereas when the lakshyartha is completely different from the shakyartha we call it as the jahatsvartha vritti so say kuntan praveshaya so kunta along with the purusha we are expanding the meaning of kunta to a person who is holding the kunta similarly kakebhyo dadhirakshatam we are expanding the meaning of kaka from crow to everything that could destroy the curd so such expansion of meaning we call it as ajahat swartha where the swartha is included in the expanded meaning whereas in ajahat swartha we are totally transforming the meaning we are leaving the actually we are forgetting the original meaning and we are transposing a different meaning as in gangayam ghoshaha so the original meaning of pravaha is completely dismissed and a new meaning so the meaning of tira is transposed on ganga similarly in gam pathaya the student is compared to a goat okay so student or the vahika it means vahika the student is compared to the cow so the original meaning of the cow is not taken so the meaning of the vahika is transposed on the cow okay ataha sa jahatsvartha vrittihi any questions is this clear Vijayalakshmi Mami yes ma'am clear now okay first I yes no so now the student is compared to vahika I understood the student is a vahika that is a slow learner he is compared to a cow okay so that is two kinds of divisions of lakshana gauni lakshana shuddha lakshana iti ekah vibhagah स्वार्था अजहत् स्वार्था लक्षणा जहत् स्वार्था लक्षणा इति अपरः विभागः सा च लक्षणा तास्थ्यादि निमित्तक लक्षणया कथं लक्ष्य अर्थस्य प्रतीतिः भवति सो देयर इज अ सम्बन्ध राइट शक्यार्थस्य कश्चित् सम्बन्धः अस्ति स च सम्बन्धः पञ्चविधः उच्यते सा च लक्षणा तात्स्थ्यादि निमित्तका तदाह तात्स्थ्यात् तथैव ताद्धर्म्यात् तत् सामीप्यात् तथैव च तत् साहचर्यात्
तादर्थ्यात् ज्ञेया वै लक्षणा बुधैः. So there are five kinds of relation through which we get the lakshyartha. तात्स्थ्य, ताद्धर्म्य, तत्सामीप्य, तत्साहचर्य, तादर्थ्य. So सर्वत्र तत् शब्देन शक्यार्थः गृह्यते. तत्स्थस्य भावः तात्स्थ्यम्. So that which is in the shakyartha. shakyarthe asti iti तत्स्थः. तत्स्थस्य भावः तात्स्थ्यम्. ताद्धर्म्यम्. तस्य धर्मः. शक्यार्थस्य धर्मः नाम गुणः. तत्सामीप्यात्. शक्यार्थस्य समीपः. तत्साहचर्यात्. So शक्यार्थेन सहितः. Okay, साहचर्य along with it. तादर्थ्यात्. So तदर्थं. तस्मै इदं. So meant for the shakyartha. इति पंचभिः लक्षणा ज्ञेया इति उदाहरणं दीयते अवगम्यते. तात्स्थ्यात् मंचाः सन्ति. मंचाः हसन्ति इत्यस्ति. मंचः. So mancha is used as a cot or a stage also. उभयत्र प्रयोगः अस्ति. So manchaः हसन्ति इत्युक्ते manchasthaः हसन्ति. So those who are sitting on the mancha, they laugh, not the manchas themselves. Okay, manchaः हसन्ति इत्यस्य the people on the stage or the people on the bed, they laugh इत्यर्थे प्रयोगः. तत्र manchasthaः हसन्ति इति लक्षण. अतः अत्र तात्स्थ्यात्. एवं ग्रामः पलायितः. So the village ran away. तत्र ग्रामस्थाः. ग्रामे ये तिष्ठन्ति ते पलायनं कृतवन्तः इत्यर्थः. अतः मंचाः सन्ति, ग्रामः पलायितः इत्यत्र तात्स्थ्यात् लक्षणा ज्ञायते. So the lakshana is तात्स्थ्य. That is those who are in the mancha or in the grama ityarthah. So prashnaha, these are the ways to understand shakyartha. No, lakshyartha. What is the relation between shakyartha and lakshyartha? See, manchaha hasanti, mancha shabdasya athava gramah palayitah. Grama shabdasya shakyartha gramaha. Right? Direct the village. The village cannot run away. So if we mean the physical village, it cannot run away. So we go to lakshana. Always remember, lakshana comes when the shakyartha does not fit. Okay, so when we are saying gramah palayitah, the shakyartha, the village does not fit. So then we have to move to the lakshyartha through a sambandha. Swashakya sambandha lakshana. Now what is the sambandha? Tatsthya. That is shakyartha sthitaha. Shakyartha gramaha. Tatra sthitaha nama gramasthaha janaha palayitah ityarthah. So these five are the relation between the shakyartha and the lakshyartha. Tadharmyat. Simho manavakaha. That boy is a lion. Ityarthe. Simhaha shakyarthaha asti. Tadharmaha. Simhasya dharmaha nama parakramaha dhairyam ityadina manavakaha jnayate. So tadharmyam. So simhasya dharmaha dhairya उत्साहादयः माणवके सन्ति. अतः तत्र ताद्धर्म्यात् सिंहो माणवकः इत्यत्र सिंहस्य सिंहसदृशे लक्षणा क्रियते. गौर्वाहीकः. तत्रापि गोः धर्माः. So the cow does not get excited easily. It cannot be pushed to do anything easily. Ataha, it's very stubborn. If it sits in one place, it is difficult to make it move. So ataha tadharmyat gaurvahikaha. So the dharma of the gauhu is being imposed on the vahika. So here the lakshyartha is derived using the tadharma, using some attributes of the simha or the gauhu. Okay, so that is not the case with gramah palayataha. You are not taking any quality of the grama. Tatstha gramasthaha ityeva arthaha. Atra tu tadharmyam tasya dharmavantaha. So simhasya gohuva ye dharmaha te lakshyarthe santi ityarthaha. Tat samipyat gangayam ghoshaha. So gangayam ghoshaha ityatra tatsthyam nasti. Ganga sthitam tiram na. So the tira is not in the Ganga.
it does not have the dharma of the Ganga also. Ganga pravahasya yah dharmah sah tire nasti. Apitu samipyam. Ganga pravahasya samipyat atra Gangayam ghoshaha ityatra Ganga padasya tiraha lakshyarthatvena svikriyate. Tat sahacharyat yashtihi praveshaya. So yashtihi dandaha. So it's a stick. So yashtihi praveshaya ityatra tat sahacharyam. So tat nama shakyarthaha yashti. Tena sahacharitaha purushaha. Yashti sahita purushan praveshaya. So it is not tatsthya. The purushas are not in the yashti. They do not have the dharma of the yashti. They are not close to the yashti. They are holding the yashti. Sahacharyam asti. Yashtya sahitan purushan praveshaya ityarthaha. Ataha tatra tat sahacharyat lakshana. Tadarthyat indrartha sthuna indraha. Indrartha sthuna. Sthuna is a pillar. Okay, a pillar which is a post. Say during a sacrifice or something, you have different posts for tying the bali for the different deities. Tatra indraha iti kaschit stambha. So one of those sthuna is called Indra. Why? Indrartha sthuna. It is meant for Indra. So it is not in Indra. It does not have the dharma of Indra. It is not near Indra. It is not associated with Indra. It is meant for Indra. Ataha tadarthyat atra sthuna Indra shabdasya Indraarthayam sthunayam lakshana. Okay, so meant for Indra. So these are the 5 ways in which the lakshyartha is derived from the shakyartha. Tatsthyat tathaiva tadharmyat tat samipyat tathaiva cha tat sahacharyat tadarthyat jnaya vai lakshana budhaihe. Tatsthyat mancha hasanti gramah palayatah tadharmyat simho manavakaha gaurvahikaha tat samipyat gangayam ghoshaha tat sahacharyat yashtihi praveshaya tadarthyat indraartha sthuna indraha. Anmayadi anupapatti pratisandhanam cha dakshana bijam. So why do we go to the lakshyartha? Anvayadi anupapatti pratisandhanam. Anvayanupapattihi. Because if we take the shakyartha, we cannot have the anvaya. Say for example, when we say gramah palayataha, the shakyartha of the grama cannot run away. So you don't have the anvaya. So anupapatti. Anupapatti mulaka lakshana. Always the lakshyartha arises only because of anupapatti. You cannot directly associate the shakyartha and understand it perfectly. So purnaha arthaha na bhavati. Yatha manavakaha simhaha. What does it mean? Does it mean he has a mane and 4 feet and a tail and all that? Anvayaha na bhavati. Simha sadrishaha tad dharmavan iti atayeva lakshana. Anvayanupapatti pratisandhanam. So understanding that there is no anvaya, tadeva lakshana bijam. So that leads to lakshana. So atra asti vyakhyane lakshanayaha nama shakya sambandhasya bijam jnapakam ityarthaha. So what shows lakshana? What is the reason for going towards the lakshyartha is understanding that there is some anupapatti. There is something which does not fit. Tathahi gangayam ghoshaha ityadau pravahadi rupa shakyarthopasthitau. So as soon as we hear the word gangayam, we think of the Ganga pravaha. Pravahadi rupa shakyartha upasthitau tatra anvaya ayogyatvadina. But the ghosha, a village, cannot be within the pravaha. Anvaya ayogyatvadina tatparya vishayatva bhave jnate. So since we know that the village cannot exist within the Ganga pravaha, so that is not the intended meaning. Tatha jnate Ganga padadehe pravahadi sambandhitvena upasthita tiradina swashakya sambandha rupaha sambandha grihyate. So only once you understand the anupapatti, then you will go towards the lakshyartha. That is something related to the shakyartha. Pravahadi sambandhitvena upasthita tiradina swashakya sambandha rupaha sambandha grihyate. Tiram Ganga pada shakya sambandhi. Ganga pada shakyam nama pravaha.
तत् सम्बन्धि तीरम् इति अनन्तरं तदुपस्थितौ तत् नाम लक्ष्यार्थोपस्थितौ अन्वयबोध्यत्वादिना सो नौ गङ्गातीरे घोषः इति अन्वयः सम्यक् भवति सो देयर इज नो प्रॉब्लम नौ अन्वयबोध्यत्वादिना तत्र तात्पर्यविषयत्वे निश्चिते so now the intended meaning is clear tadvishayakah shabdabodhah jayate so then the shabdabodha is complete you have understood the meaning of that sentence so first you know the shakyartha you realize that there is some misfit so then you try to bring in an associated meaning called the lakshyartha so once we have the lakshyartha it fits in to the vivaksha or the intended meaning and then you understand the sentence so it is a longer process than just understanding the meaning of the word okay atah अन्वयादि अनुपप्रतिसन्धानं च लक्षणा बीजम् वस्तुतस्तु तात्पर्यानुपपत्ति प्रतिसन्धानमेव तद्बीजम् इत्युच्यते अग्रे पठामः so there is some more to lakshana there is not much I was actually hoping to finish lakshana today but well since it's already 10:30 we have 2 more pages to go or 3 more so in the next class we will complete lakshana any questions no so we will अद्यतन संक्षेपः शक्य सम्बन्धः लक्षणा इति दृष्टं शक्यार्थेन सह सम्बन्धः लक्षणा शब्देन अभिधीयते सा द्विविधा गौणी शुद्धा यत्र सादृश्य सम्बन्धेन लक्ष्यार्थ प्रतीतिः तत्र गौणी लक्षणा यथा अग्निर्माणवकः यत्र तु सादृश्य भिन्न सम्बन्धेन लक्ष्यार्थ प्रतीतिः सा शुद्धा लक्षणा यथा गंगायां घोषः पुनः सा द्विविधा अजहत्स्वार्था जहत्स्वार्था यत्र स्वार्थ संवलित परार्थाभिधायित्वं सा अजहत्स्वार्था लक्षणा यथा काकेभ्यो दधिरक्ष्यताम् इत्यत्र काकसहित सर्व दध्युपघातकाः लक्ष्यार्थत्वेन स्वीक्रियन्ते जहत्स्वार्थ स्वार्थ परित्यागेन अन्यार्थ अभिधायकत्वं जहत्स्वार्थात्वं यथा मञ्चाः क्रोशन्ति मञ्चानां क्रोशनं न भवति अतः मंचस्थाः पुरुषाः so manchaartham tyaktva so leaving the shakyartha of the mancha we are going to the purushaah tat sthitaah purushaah kroshanti athava hasanti iti prayogah atah sa jahatsvartha lakshana there is also one more jahad ajahatsvartha tattu agrima varge pathamah so tatsthyadi nimittika lakshana so lakshanayam pancha nimittani तात्स्थ्यात् तथैव ताद्धर्म्यात् तत्सामीप्यात् तथैव च तत्साहचर्यात् तादर्थ्यात् ज्ञेया वै लक्षणा बुधैः तात्स्थ्यात् मञ्चाः क्रोशन्ति मञ्चस्थिताः पुरुषाः इत्यर्थः तत्र तात्स्थ्यात् लक्ष्यार्थ प्रतीतिः ताद्धर्म्यम् अग्निर्माणवकः तत्र अग्निसदृशः अग्नेः धर्माः माणवके आरोप्यन्ते तत्सामीप्यात् गंगायां घोषः तीरपदार्थः शक्यार्थ प्रवाह समीपे अस्ति तत्साहचर्यात् कुन्तान् प्रवेशय कुन्तास्त्र सहिताः पुरुषाः इत्यत्र साहचर्येण कुन्तपदेन कुन्तास्त्र सहित पुरुषाणां प्रतीतिः भवति तादर्थ्यात् इन्द्रः स्थूणा कश्चित् स्तम्भः इन्द्रः इत्युच्यते तत्र इन्द्रार्थः इति अर्थः तादर्थ्यात् तत्र लक्षणा इन्द्र शब्दस्य इन्द्रार्थत्वे लक्षणा something which is meant for indra okay एतद् दृष्टम् अन्वयानुपपत्ति प्रतिसन्धानं लक्षणा बीजम् इति दृष्टम् अग्रे पश्यामः शिवं नत्वा हि नागेशेन आनिन्द्या परमा लघुः वैयाकरण सिद्धान्त मञ्जूषैषा विरच्यते धन्यवादः।